अथ 56 सर्गः। सा तथोक्ता तु वैदेही निर्भया शोककर्षिता तृणमन्तरतः कृत्वा रावणम् प्रत्यभाषत। राजा दशरथो नाम धर्मसेतुरिवाचलः सत्यसन्धः परिज्ञातो यस्य पुत्रः स राघवः। रामो नाम स धर्मात्मा त्रिषु लोकेषु विश्रुतः दीर्घबाहुर्विशालाक्षो दैवतम् सपतिर्मम। इक्ष्वाकूणाम् कुले जातः सिंहस्कन्धो महाद्युतिः लक्ष्मणेन सह भ्रात्रा यस्ते प्राणान् वधिष्यति। प्रत्यक्षम् यद्यहम् तस्य त्वया वैधर्षिता बलात् शयिता त्वम् हतः सङ्ख्ये जनस्थाने यथा खरः। य एते राक्षसाः प्रोक्ता घोररूपा महाबलाः राघवे निर्विशाः सर्वे सुपर्णे पन्नगा यथा। तस्य ज्या विप्रमुक्तास्ते शराः काञ्चनभूषणाः शरीरम् विधमिष्यन्ति गङ्गाकूलमिवोर्मयः। असुरैर्वासुरैर्वा त्वम् यद्यबध्योऽसि रावण उत्पाद्य सुमहद्वैरम् जीवंस्तस्य न मोक्ष्यसे। स ते जीवितशेषस्य राघवोऽन्तकरो बली पशोर्यूपगतस्येव जीवितम् तव दुर्लभम्। यदि पश्येत् स रामस्त्वाम् रोषदीप्तेन चक्षुषा रक्षस्त्वमद्य निर्दग्धो यथा रुद्रेण मन्मथः। यश्चन्द्रम् नभसो भूमौ पातयेन्नाशयेत वा सागरम् शोषयेद्वापि स सीताम् मोचयेदिह। गतासुस्त्वम् गतश्रीको गतसत्त्वो गतेन्द्रियः लङ्का वैधव्यसंयुक्ता त्वत्कृतेन भविष्यति। न ते पापमिदम् कर्म सुखोदर्कम् भविष्यति। याहम् नीता विना भावम् पतिपार्श्वात् त्वया बलात् स हि देवरसंयुक्तो मम भर्ता महाद्युतिः। निर्भयो वीर्यमाश्रित्य शून्ये वसति दण्डके स ते वीर्यम् बलम् दर्पमुत्सेकम् च तथाविधम् अपनेष्यति गात्रेभ्यः शरवर्षेण संयुगे। यदा विनाशो भूतानाम् दृश्यते कालचोदितः तदा कार्ये प्रमाद्यन्ति नराः कालवशङ्गताः। माम् प्रधृष्यसते कालः प्राप्तोऽयम् राक्षसाधमा आत्मनो राक्षसानाम् च वधायान्तः पुरस्य च। न शक्या यज्ञमध्यस्था वेदिसृग्भाण्डमण्डिता द्विजातिमन्त्रसम्पूता चण्डालेनावमर्दितुम्। तथाहम् धर्मनित्यस्य धर्मपत्नी दृढव्रता त्वया स्प्रष्टुम् न शक्याहम् राक्षसाधमपापिना। क्रीडन्ती राजहंसेन पद्मषण्डेषु नित्यशः हंसी सा तृणमध्यस्थम् कथम् द्रक्ष्येत मद्गुकम्। इदम् शरीरम् निःसंज्ञम् बन्धवाघातयस्व वा नेदम् शरीरम् रक्ष्यम् मे जीवितम् वापि राक्षसा। न तु शक्यमपक्रोशम् पृथिव्याम् दातुमात्मनः। एवमुक्त्वा तु वैदेही क्रोधात् सुपरुषम् वचः। रावणम् जानकी तत्र पुनर्नोवाच किञ्चन। सीताया वचनम् श्रुत्वा परुषम् रोमहर्षणम् प्रत्युवाच ततः सीताम् भयसन्दर्शनम् वचः। शृणु मैथिलिमद्वाक्यम् मासान् 12 भामिनी कालेनानेन नाभ्येष यदि माम् चारुहासिनी। ततस्त्वाम् प्रातराशार्थम् सूदाश्छेत्स्यन्ति लेशशः। इत्युक्त्वा परुषम् वाक्यम् रावणः शत्रुरावणः। राक्षसीश्च ततः क्रुद्ध इदम् वचनमब्रवीत्। शीघ्रमेव हि राक्षस्यो विरूपा घोरदर्शनाः दर्पमस्यापनेष्यन्तु मांसशोणितभोजनाः। वचनादेव तास्तस्य सुघोराघोरदर्शनाः कृतप्राञ्जलयो भूत्वा मैथिलीम् पर्यवारयन्। सताः प्रोवाच राजासौ रावणो घोरदर्शनाः प्रचल्य चरणोत्कर्षैर्दारयन्निव मेदिनीम्। अशोकवनिका मध्ये मैथिली नीयतामिति।
तत्रेयम् रक्ष्यताम् गूढम् युष्माभिः परिवारिता तत्रैनाम् तर्जनैर्घोरैः पुनः सान्त्वैश्च मैथिलीम् आनयध्वम् वशम् सर्वा वन्याम् गजवधूमिव इति प्रतिसमादिष्टा राक्षस्यो रावणेन ताः अशोकवनिकाम् जग्मुर्मैथिलीम् परिगृह्यतु सर्वकामफलैर्वृक्षैर्नानापुष्पफलैर्वृताम् सर्वकालमदैश्चापि द्विजैः समुपसेविताम् सा तु शोकपरीताङ्गी मैथिली जनकात्मजा राक्षसी वशमापन्ना व्याघ्रीणाम् हरिणी यथा शोकेन महता ग्रस्ता मैथिली जनकात्मजा न शर्म लभते भीरुः पाशबद्धा मृगी यथा न विन्दते तत्र तु शर्म मैथिली विरूपनेत्राभिरतीव तर्जिता पतिम् स्मरन्ती दयितम् च देवरम् विचेतना भूद्भयशोकपीडिता इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 56 सर्गः।